श्रीगुरुभ्यो नमः परमगुरुभ्यो नमः श्रीमदानन्दतीर्थभगवत्पादाचार्यगुरुभ्यो नमः हरिः ओं अथ द्वादशस्तोत्रे षष्ठोऽध्यायः मत्स्यकरूपलयोदविहारिन् वेदविनेत्रचतुर्मुखवन्द्य कूर्मस्वरूपकमन्दरधारिन् लोकविधारकदेववरेण्य सूकररूपकदानवशत्रो सूकररूपक दानवशत्रो भूमिविधारकयज्ञवराङ्ग देवनृसिंहहिरण्यकशत्रो सर्वभयान्तकदैवतबन्धो वामनवानवमाणवमेषा दैत्यवरान्तककारणरूपा का रामभृगूद्वः सूर्जितदीप्ते क्षत्रकुलान्तकशम्भुवरेण्या राघवराघव राक्षसशत्रो मारुतिवल्लभजानकिकान्त देवकीनन्दन सुन्दररूपा रुक्मिणीवल्लभपाण्डवबन्धो देवकीनन्दन नन्दकुमारा वृन्दावनार्चनचन् गोकुलचन्द्र नन्दपलाशनसुन्दररूपा नन्दित गोकुलवन्दितपाद इन्द्रसुतावकनन्दकहस्ता चन्दनचर्चितसुन्दरिनाथ इन्दीवरोदरदलनयना मन्दरधारिन् गोविन्द वन्दे चन्द्रशतानन कन्दसुहासानन्दितदैवतानन्दसुपूर्णा दैत्यविमोहक नित्यसुखादे देवसुबोधकबुद्धस्वरूपा दुष्टकुलान्तककल्किस्वरूपा धर्मविवर्धनमूलयुगादे ನಾರಾಯಣ ಅಮಕಾರಣಮೂರ್ತೆ ಪೂರ್ಣಗುಣರ್ಣವ ನಿತ್ಯಸುಬೋಧ ಆನಂದತೀರ್ಥ ಹರಿಗಾತ ಪಾಪಹರ ಶುಭ ನಿತ್ಯಸುಖಾ ಇಶಸ್ತೋತ್ರ ಷ್ಠೋಧ್ಯಾಪೂರ್ಣ ಶ್ರೀಕೃಷ್ಣರ್ಪಣಮಸ್ತು ಶ್ರೀಗುರುಭ್ಯೋ ನಮಃ ಪರಮಗುರುಭ್ಯೋ ನಮಃ श्रीमदानन्दतीर्थभगवत्पादाचार्यगुरुभ्यो नमः हरिः ओम् अथ द्वादशस्तोत्रे षष्ठयोहारः